ससे भूमि सुतोपदस्य गुरु च शुक्रासनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु सूर्य सौरमतन्तुरत् परविं सरमङ्गलं मङ्गला सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रासुतं संसनीं राहुर्बाहुबलं करोति सततं केतुकुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सर्वे सर्वेण कुलाग्रह सूर्यादिनवग्रह देवताभ्यो नमो नमः रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः श्रीरामचन्द्राय नमो नमः मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां पृष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये भूहनुमते नमो नमः गन्धाक्षपुष्पाणि समर्पयामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलायतनमरे तदेव लग्नं सुदनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते तेङ्गुं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय येषां निवरस्यामो हृदस्थो जनार्दनः श्रीमन्मः गणाधिपतये नमो नमः वर्णाहितदेवताभ्यो नमो नमः कार्य की जय।